नमः सर्वेभ्यः। अद्य अहं भवतः कृते एकां विलक्षणां कथां पाठयिष्यामि। अस्यां कथायाम् एकः असाधारणः पात्रः अस्ति। अहो आचार्ये, असाधारणः पात्रः कः सः? किं देवः? किं च वनचरः? न, सः न देवः न च राक्षसः। साधारणः एव पक्षी आसीत्। पक्षी? परन्तु आचार्ये, यदि सः केवलं पक्षी आसीत् कथं कथा अद्भुता भवेत्? एषः एव रहस्यः। सः पक्षी अन्यैः पक्षिभिः पूर्णतः भिन्नः आसीत्। किं तस्य रूपे विशेषः आसीत् वा तस्य वाणी विचित्रा आसीत्? तस्य रूपे एव महदाश्चर्यमासीत्। तस्य पङ्खाः अन्येषामिव न आसन्। आचार्ये, सः पक्षी मानवानां समीपम् आगच्छत् किम्? आम्, सः एकस्मिन् गृहे आगच्छत्। तेन गृहे बहवः आश्चर्यजनकाः घटनाः अभवन्। अहो, कृपया वदतु, अस्माकं मनसि महान् कौतूहलम् उत्पन्नम्। साधु साधु, तर्हि सर्वे सावधानाः भवन्तु। अधुना वयं प्रविशामः अस्य अद्भुतस्य पक्षिणः रहस्यमयं जीवनम्।